वाजीशक्तिरभीच्याः सर्वतो रसकले भद्रमावदा विश्वतो रसकले पुण्यमावदा याज्याद्वच्चर्वयाज्या पुण्यामेव लक्ष्मी संभावयति पुण्यां लक्ष्मी एवं संस्कृते यत्पुण्यं नक्षत्रं तद्भक्तुर्वेदामकुशं यथा वै सूर्योदयति यद नक्षत्रं नैति यावत् तत्र सूर्यो गच्छेत् यत्र जगन्यं पश्येत् तावत् कुर्वेत् यत्कार्ये स्यात् वा पुण्याहं एव कुरुते ॐ पुण्याहं भवन्तो ब्रवन्तु ॐ पुण्याहं स्वस्तये वायुं ब्रह्मामहे सोमो सर्वगणस्वस्तये स्वस्तयादित्याः स्वभवन्तरः आदित्योदयेति स्वस्तये वेदप्रियच्छन्ति स्वस्तिच्छन्ति स्वस्तिरेन्द्रावृतस्रवाः स्वस्तिनः पूषा विश्ववेदाः स्वस्तिनस्तारिक्षो विष्णुदेविः स्वस्तिनो बृहस्पतिर्ददातु अष्टौ देवांसौ सौम्यातः चतुस्रो देवीरिन्द्रा स्रष्टाः देयज्ञमातरसप्रस्था సంవత్సరేణ మృదగ్గు స్వస్తి. అందరూ కూడా నమస్కారం చేస్తూ చెప్పండి. మహ్యం సహా కుటుంబాయ శుద్ధి వృద్ధి అభ్యుదయ కర్మణి మహాజన నమః కుర్వాణాయ ఆశీర్వచనం అపేక్ష మానాయ ఆయుష్మతే స్వస్తి భవంతః బ్రవంతు. ఆయుష్మతే స్వస్తి వోగు స్వస్తి వామదక్షిణహస్తాభ్యాం ముఖసమాగమసావుద్ధరేతు స్వస్తి పుణ్యాః సమృద్ధిరస్తు వరసంపూర్ణమస్తు పరమశివగోత్రాభివృద్ధిరస్తు శాంతి పుష్టి జుష్టి చాస్తు. పునర్విగో బ్రాహ్మణేభ్యः.